ओम नमः शिवाय। राधा अष्टमी है श्री वृषभानुनंदिनी राधा रानी के प्राकट्योत्सव, प्रेम और माधुर्य का परम पर्व। भक्ति के मार्ग में राधा नाम का जप साधक के हृदय को रस सिंधु बना देता है और हर नाम के साथ मिलता है श्री कृष्ण का परम सान्निध्य। इसी प्रेम रस से ओतप्रोत प्रस्तुत है श्री राधा अष्टोत्तर शतनाम स्तोत्रम, जहां राधा रानी के 108 पावन नामों का श्रवण साधक को सौभाग्य, शांति और अखंड भक्ति का वरदान देता है। आइए इस राधा अष्टमी पर प्रेममयी राधा नाम के संकीर्तन में डूब जाएं और अपने जीवन को दिव्य बना लें। अथ श्री राधा अष्टोत्तर शतनाम स्तोत्रम्। अथास्याः संप्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य संकीर्तनादेव श्रीकृष्णं वशये ध्रुवम्। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपी वेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धारा धराधृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डिता याभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्च क्रमेणास्या न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव। श्रीकृष्णं वशये ध्रुवं। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपीवेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धारा धराधृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डिता याभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्च क्रमेणास्या न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवं। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपीवेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता। विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धारा धरा धृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डिता याभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्च क्रमेणास्या न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवम्। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपीवेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धारा धरा धृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता। खण्डितायाभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्चक्रमेणास्य न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवम्। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपीवेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धाराधरा धृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डितायाभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्चक्रमेणास्य न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवम्। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपीवेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धारा धराधृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डिता याभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्चक्रमेणास्या न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवम्। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपीवेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी। सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धारा धराधृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डिता याभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्चक्रमेणास्य न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवम्। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपीवेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धारा धराधृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला। शीलालीलाललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डितायाभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्च क्रमेणास्य न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवम्। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपी वेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धारा धराधृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डितायाभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्चक्रमेणास्य न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवम्। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपीवेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धाराधरा धृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डिता याभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्चक्रमेणास्य न्यसेन्मन्त्रान् पृथक् पृथक्। अथास्याः सम्प्रवक्ष्यामि नाम्नामष्टोत्तरं शतं यस्य सङ्कीर्तनादेव श्रीकृष्णं वशये ध्रुवम्। राधिका सुन्दरी गोपी कृष्णसङ्गमकारिणी चञ्चलाक्षी कुरङ्गाक्षी गान्धर्वी वृषभानुजा वीणापाणिः स्मितमुखी रक्ताशोकलतालया गोवर्धनचरी गोपी गोपीवेशमनोहरा चन्द्रावली सपत्नी च दर्पणस्था कलावती कृपावती सुप्रतीका तरुणी हृदयङ्गमा कृष्णप्रिया कृष्णसखी विपरीतरतिप्रिया। प्रवीणा सुरतप्रीता चन्द्रास्या चारुविग्रहा केकराक्षा हरिः कान्ता महालक्ष्मीः सुकेशिनी सङ्केतवटसंस्थाना कमनीया च कामिनी वृषभानुसुता राधा किशोरी ललिता लता विद्युद्वल्ली काञ्चनाभा कुमारी मुग्धवेशिनी केशिनी केशवसखी नवनीतैकविक्रया षोडशाब्दा कलापूर्णा जारिणी जारसङ्गिनी हर्षिणी वर्षिणी वीरा धीरा धाराधरा धृतिः गौवनस्था वनस्था च मधुरा मधुराकृतिः वृषभानुपुरावासा मानलीला विशारदा दानलीला दानदात्री दण्डहस्ता भुवोन्नता सुस्तनी मधुरास्या च बिम्बोष्ठी पञ्चमस्वरा सङ्गीतकुशला सेव्या कृष्णवश्यत्वकारिणी तारिणी हारिणी ह्रीला शीला लीला ललामिका गोपाली दधिविक्रेत्री प्रौढा मुग्धा च मध्यका स्वाधीनपतिका चोक्ता खण्डिता याभिसारिका रसिका रसिनी रस्या रसनास्त्रैकशेवधिः पालिका लालिका लज्जा लालसा ललनामणिः बहुरूपा सुरूपा च सुप्रसन्ना महामतिः मरालगमना मत्ता मन्त्रिणी मन्त्रनायिका मन्त्रराजैकसंसेव्या मन्त्रराजैकसिद्धिदा अष्टादशाक्षरफला अष्टाक्षरनिषेविता इत्येतद्राधिका देव्या नाम्नामष्टोत्तरशतं कीर्तयेत् प्रातरुत्थाय कृष्णवश्यत्वसिद्धये एकैकनामोच्चारेण वशी भवति केशवः। वदने चैव कण्ठे च बाह्वोरुरसि चोदरे पादयोश्च क्रमेणास्या न्यसेन्मन्त्रान् पृथक् पृथक् इत्योर्ध्वाम्नाये राधाष्टोत्तरशतनाम कथनं श्रीराधादेव्यार्पणमस्तु।